वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरदा सरदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ఓం గం గణపతయే నమః సద్గురవే నమః శ్రీ మహాసరస్వత్యై నమః శ్రీలక్ష్మీ నారాయణాభ్యాం నమః ఓం శ్రీ పరమాత్మనే నమః గురువాయుపురాధీశం విష్ణుం నారాయణం హరిం వాసుదేవం జగన్నాథం కృష్ణం వందే జగద్గురుం నారాయణ భట్టతిరికృతం శ్రీమన్నారాయణీయం సప్తాహ పారాయణ క్రమంలో మనం చిట్ట చివరి పారాయణ రోజైనటువంటి సప్తమ దినానికి చేరుకున్నామమ్మా. సప్తమ దిన పారాయణ పరంగా మనం 10 దశకాలు పారాయణ చేయబోతున్నాం. 91 నుంచి 100వ దశకం వరకు పారాయణ చేసుకుందాం. ఏమ్మా, పారాయణ ఆరంభించుకుందాం. ఏకాదశ స్కంధ పరిచ్ఛేదం 91వ దశకం భక్తి స్వరూప వర్ణనం. श्रीकृष्णत्वत्पदोपासनमभयतमं बद्धमिथ्यार्थदृष्टेः मर्त्यस्यार्थस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यत्तावत्त्वत्प्रणीतानिह भजन विधिना स्थितो मोहमार्गे धावन्नप्यावृताक्षः स्खलति न कुहचिद्देवदेवाखिलात्मन्। श्रीलक्ष्मीनारायणाभ्यां नमः। भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि जात्यापीह स्वपाकस्त्वयि निहितमनः कर्म वागिन्द्रियार्ध प्राणो विश्वं पुनीते न तु विमुखमनास्त्वत्पदाद्विप्रवर्यः। श्रीलक्ष्मीनारायणाभ्यां नमः। भीतिर्नाम द्वितीयाद्भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथासेक्ति बुद्ध्या निरुन्ध्यां मायाविद्धेतु तस्मिन् पुनरपि न तथा भाति मायाधिनाथं
तं त्वां भक्त्या महत्या सततमनुभजन्निसभीतिं विजह्याम्। श्रीलक्ष्मीनारायणाभ्यां नमः। भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रियैव जगति श्रीमतां सङ्गमेन तत्सङ्गो देवभूयान्मम खलु सततं तन्मुखादुन्मिषद्भिः त्वन्माहात्म्यप्रकारैर्भवति च सुदृढा भक्तिरुद्धूतपाप। श्रीलक्ष्मीनारायणाभ्यां नमः। श्रियो मार्गेषु भक्तावधिकबहुमतिर्जन्म करुमाणि भूयो गायन् क्षेमाणि नामान्यपि तदुभयतः प्रेद्रुतं प्रेद्रुतात्मा उद्यद्धासः कदाचित् कुहुचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन्नयि कुरु करुणां लोकबाह्यश्च रेयम्। श्रीलक्ष्मीनारायणाभ्यां नमः। भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमतिस्त्वन्मयान्यानमानि त्वत्सेवायां हि सिद्ध्येन्मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव। श्रीलक्ष्मीनारायणाभ्यां नमः। नो मुह्यन् क्षुद्रुडाद्यैर्भवसरणिभवैस्त्वन्निलीनाशयत्वात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदादप्रकम्पः इष्टानिष्टेषु तुष्टिव्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्त्वन्नखेन्दोरधिकशिशिरितेनात्मना सञ्चरेयम्। श्रीलक्ष्मीनारायणाभ्यां नमः। भूतेष्वेषु त्वदैक्ये स्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपाद्वेट्सु भूयादुपेक्षा अर्चायां वा समर्चा कुतुकमुरुतरश्रद्धया वर्धतां मे त्वत्संसेवी तथापि द्रुतमुपलभते भक्तलोकोत्तमत्वम्। श्रीलक्ष्मीनारायणाभ्यां नमः। आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाद्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावलिविवशगतीन् दुःखजाले क्षिपन्ति त्वन्मायामाभिभून्मामयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेत्यवददयि विभो
सिद्धयोगी प्रबुद्धः। श्रीलक्ष्मीनारायणाभ्यां नमः। दुःखान्यालोक्य जन्तुष्वलमुदितविवेकोऽहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथाद्युद्भवद्भक्तिभूमा मायामेनां तरित्वा परमसुखमये त्वत्पदे मोदिता हे। तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान्। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. భక్తి స్వరూప వర్ణనం అను 91వ దశకం సమాప్తం. 92వ దశకం కర్మమిశ్ర భక్తి స్వరూపం. వేదై సర్వాణి కర్మాణ్యఫలపరతయా వర్ణితానీతి బుద్ధ్వా तानि त्वय्यर्पितान्येव हि समनुचरन्यानि नैष्कर्म्यमीश मा भूद्वैदैर्निषिद्धे कुहचिदपि मनः कर्म वाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पये चित्प्रकाशे। श्रीलक्ष्मीनारायणाभ्यां नमः। यस्त्वन्यः कर्मयोगस्तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां सत्वैकरूपां दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैरपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदधदयि विभो त्वत्प्रसादं भजेयम्। श्रीलक्ष्मीनारायणाभ्यां नमः। स्त्रीसूद्रास्त्वत्कथादिश्रवणविरहिता आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोचाम्यशान्तान् वृत्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृथा माम्। श्रीलक्ष्मीनारायणाभ्यां नमः। पापोऽयं कृष्णतामेत्यभिलपति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि भ्राता मे वन्ध्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतिंस्तादृशं मा कृथा माम्। श्रीलक्ष्मीनारायणाभ्यां नमः। श्वेतच्छायं कृते त्वामुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्रुस्सुवाद्यं पितमरुणतनुं यज्ञरूपं यजन्ते। సృక్స్రువాలు ఇవి హోమం చేసేవి. సేవంతే తంత్రమార్గైర్విలసదరిగదం ద్వాపరే శ్యామలాంగం నీలం సంకీర్తనాద్యైరిహ కలిసమయే
मानुषास्त्वां भजन्ते। श्रीलक्ष्मीनारायणाभ्यां नमः। सोऽयं कालेय कालो जयति मुररिपो यत्र संकीर्तनाद्यैः निर्यत्नैरेव मार्गैरखिलद न चिरात् त्वत्प्रसादं भजन्ते। जातास्त्रेता कृता दावसि जातास्त्रेता कृतादावपि हि किल कलौ सम्भवं कामयन्ते। दैवात् तत्रैव जातान् विषयविषरसैर्मा विभो वञ्चयास्मान्। श्रीलक्ष्मीनारायणाभ्यां नमः। भक्तास्तावत्कलौ स्यूर्ध्रमिळभुवि ततो भूरिशस्तत्र चोच्चैः कावेरीं ताम्रपर्णीमनु किल कृतमालां च पुण्यां प्रतीचीम्। हा मामाप्येतदन्तर्भवमपि च विभो किञ्चिदं चेद्रसं त्वय्याशापाशैर्निबध्य भ्रमयन भगवन् पूरय त्वन्निषेवाम्। श्रीलक्ष्मीनारायणाभ्यां नमः। दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित् परीक्षित् हन्तुं व्याकृष्टखड्गोऽपि न विनिहतवान् सारवेदी गुणां स्यात् त्वत्सेवाद्यासु सिद्ध्यै त्वत्सेवाद्यासु सिद्ध्येद सदिह न तथा त्वत्परे चैष भीरुः यत्तु प्रागेव रोगादिभिरपहरते तत्र यो शिक्षयैनम्। श्रीलक्ष्मीनारायणाभ्यां नमः। गङ्गा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैके तथा एकादशी नामवर्णाः एतान्यष्टाप्ययत्नान्नयि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिं दधुर्ऋषयस्तेषु मां सज्जयेथाः। श्रीलक्ष्मीनारायणाभ्यां नमः। देवर्षीणां पितॄणामपि न पुनर्ऋणी किङ्करो वास भूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माप्यखिलमपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोत्थतापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः। श्रीलक्ष्मीनारायणाभ्यां नमः। కర్మ మిశ్ర భక్తి స్వరూపం అను 92వ దశకం సమాప్తం. 93వ దశకం 24 మంది గురువులు. बन्धु स्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्यमान् वीक्ष्य मायाविलासम्
नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेधो वा कथं तौ त्वयि निहितमतेर्वीतवैषम्यबुद्धेः। श्रीलक्ष्मीनारायणाभ्यां नमः। क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्जनिर्दुर्लभैव तत्राप्यात्मात्मानः तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुर्यस्त्वयि न्यस्तचेताः तापोच्चित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वत्कारुण्ये प्रवृत्ते कैवहनहि गुरुर्लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिर्न हि चलति ततः सत्क्षमां शिक्षयेयम् गृह्णीयामि सततद्विषयपरिचयेऽप्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशाद्भातु निर्लेपता च। श्रीलक्ष्मीनारायणाभ्यां नमः। स्वच्छस्यां पावनोऽहं मधुरवुदकवत् वह्निवन्मास्म गृह्णामि सर्वान्नीनोऽपि दोषं तरुषुतमिव मां सर्वभूतेष्ववेयां पुष्टिर्नष्टिः कलानां शशिन इव तनोर्नात्मनोऽस्तीति विद्यां तोयादिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात्। श्रीलक्ष्मीनारायणाभ्यां नमः। स्नेहाद्व्याधातपुत्रप्रणयमृतकपोतायितो मास्म भुवं प्राप्तं प्राश्नन् सहेयक्षुधमपि सेयुवत् सिन्धुवत् श्यामगाधः मापप्तं योषिदादौ शिखिनिशलभवद्भृङ्गवत् सारभागी भूयासं किं तु तद्वदनचयन वशान्माहमीश प्रणेशम्। श्रीलक्ष्मीनारायणाभ्यां नमः। मा बुद्ध्यासं तरुण्या गजैव वशया नार्जयेयं धनौघं हर्तान्यस्तं हि माध्वीहर इव मृगवन्मामुहं ग्राम्यगीतैः नात्यासज्जेय भोज्ये झुष इव बडिसे पिङ्गळावन्निरासः सुप्यां भर्तव्ययोगात् पुरर इव विभो सामिषोऽन्त्यैर्न हन्यै। श्रीलक्ष्मीनारायणाभ्यां नमः। वर्तेयत्यक्तमानः सुखमतिशिशुवन्निस्सहायश्चरेयं कन्यायाय एकशेषो वलय विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै
परमिषु कृदिवक्ष्माभृदाया नघोषम् गेहेष्वन्यप्रणीतेष्वहिरिव निवसान्युन्दुरोर्मन्दिरेषु। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षयेऽपि सकारात् विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते संचिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात्। श्रीलक्ष्मीनारायणाभ्यां नमः। हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेम हेतोः गेहे वित्ते कळत्रादिषु च विवसितास्त्वत्पदं विस्मरन्ति सोऽयं वह्ने सुनो वा परमिह परतः साम्प्रतं चाक्षिकर्णत्वजिह्वाद्या विकर्षं त्यवसमत इतः कोऽपि न त्वत्पदाब्जे। श्रीलक्ष्मीनारायणाभ्यां नमः। दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं दृढिष्ठां कुरु तव पद पङ्केरुहे पङ्कजाक्ष नूनं नानाभवान्ते समधिगतमिमं मुक्तिदं विप्रदेहं क्षुद्रेहाहन्तमाक्षिपविषयरसे पाहि मां मारुतेश। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. 24 మంది గురువులు అను 93వ దశకం సమాప్తం. 94వ దశకం తత్వజ్ఞానోత్పత్తి. शुद्धानिष्कामधर्मैः प्रवरगुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादिव्यपगतमखिलं व्याप्तमावेदयन्ते नानात्वस्थौल्यकार्स्यादितु गुणजवपुस्सङ्गतोऽध्यासितं ते वह्नेर्दारुप्रभेदेष्विव महदणुता दीप्तता शान्ततादि। श्रीलक्ष्मीनारायणाभ्यां नमः. आचार्याख्याधरस्थारणि समनुमिलच्चिष्यरूपोत्तरारण्यावेधोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाने करुमालीवासना तत्कृततनुभुवनभ्रान्तिकान्तारपूरे दाह्याभावेन विद्यासिखिनि च विरते त्वन्मयी खल्वस्था। श्रीलक्ष्मीनारायणाभ्यां नमः. एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिलक्लेशहानेरुपायो नैकान्तात्यन्तिकास्ते
ऋषिवदगदषाड्गुण्यषट्कर्मयोगाः दुर्वैकल्यैरकल्यापि निगमपथास्तत्फलान्यप्यवाप्ताः मत्तस्त्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्तान् विषादान्। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वल्लोकादन्यलोकः क्वनु भयरहितो यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूः पद्मनाभ। एवं भावे त्वधर्मार्जितबहुतमसां का कथा नारकाणां तन्मे त्वं छिन्धि बन्धं वरद कृपणबन्धो कृपापूरसिन्धो। श्रीलक्ष्मीनारायणाभ्यां नमः। याथार्ध्यात्वन्मयस्येव हि मम न विभो वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवती च भिदातावती तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसान् नापरो निर्व्यथात्मा। श्रीलक्ष्मीनारायणाभ्यां नमः। जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामाशुद्धबद्धेर्न च लघुमनसशोधनं भक्तितोऽन्यत् तन्मे विष्णो कृपीष्ट तन्मे विष्णो कृषीष्ठास्त्वयि कृतसकलप्रार्पणं भक्तिभारम् येन स्यामंशु किञ्चित् गुरुवचनमिलत्वत्प्रबोधस्त्वदात्मा। श्रीलक्ष्मीनारायणाभ्यां नमः। शब्दब्रह्मण्यपीह प्रयतितमनसस्त्वां न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामाः सकलमलहरा दिव्यलीलावताराः सच्चित्सान्द्रं च रूपं तव न निगदितं तां न वाचं धियासं। श्रीलक्ष्मीनारायणाभ्यां नमः। यो यावान् यादृशोऽता त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावस्त्वदनुभजनमेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रिप्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजानतिनुतिगुणकर्मानुकीर्त्यादरोऽपि। श्रीलक्ष्मीनारायणाभ्यां नमः। येद्यल्लभ्येत तत्तस्तव समुपहृतं देवदासोऽस्मि तेऽहं
त्वद्गेहान्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसितचतुर्बाहु बाहुम् आराधये त्वाम् त्वत्प्रेमार्द्रत्वरूपो मम सततमभीष्यन्दताम् भक्तियोगः। श्रीलक्ष्मीनारायणाभ्यां नमः। ऐक्यं ते दानहोमव्रतनियमतपः साङ्ख्ययोगैर्दुरापम् त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयेष्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णा वातालयेश। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. తత్వజ్ఞానోత్పత్తియను 94వ దశకం సమాప్తం. 95వ దశకం ధ్యానయోగం. ఆదౌ హిరణ్యగర్భీం తనుమవికలజీవాత్మికామాస్థితస్త్వం जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विस्मयोने तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन छित्त्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव। श्रीलक्ष्मीनारायणाभ्यां नमः। सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवार चित्तं तावद्गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिशरणमिति भवान् हंसरूपी न्यगादीत्। श्रीलक्ष्मीनारायणाभ्यां नमः। सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च सान्ता बहुविधगतयः कृष्ण तेभ्यो भवेयुः। त्वं चाचख्याथ सख्येन नुमहिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात्। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वद्भक्त्या तुष्टबुद्धे सुखमिह चरतो विच्युतास्य चासाः सर्वाः स्युः सौख्यमय्यः सलिलकुहरगस्येव तोह्यैकमय्यः सोऽयं खल्विन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्ये
प्रेप्यनीहः। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रियाशान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः। सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारु प्रपञ्चम्। त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मिदः क्वेन्द्रियाणाम्। श्रीलक्ष्मीनारायणाभ्यां नमः। चित्तार्द्रीभावमुच्चैर्वपुषु च पुलकं हर्षभाष्पं च हित्वा चित्तं शुध्येत् कथं वा किमु बहुतपसा विद्यया वीतभक्तेः। त्वद्गाथास्वादसिद्धां जनसततमरीमृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तयो तर्ककोट्या। श्रीलक्ष्मीनारायणाभ्यां नमः। ध्यानं ते शीलयेयं समत समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्षः पूरकाद्यैर्जितपवनपथश्चित्तपद्मं त्ववाञ्छम् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलजलधरश्यामलं कोमलाङ्गम्। श्रीलक्ष्मीनारायणाभ्यां नमः। आनीलश्लेष्टकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यं दार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामम् श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनाच्छायचेलं चारुस्निग्धोरुमम्भोरुहललितपदं भावयेऽहं भवन्तम्। श्रीलक्ष्मीनारायणाभ्यां नमः। सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति मुहुर्धारयन्निशचितं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम्। श्रीलक्ष्मीनारायणाभ्यां नमः। इत्थं त्वध्यानयोगे सति पुनरಣಿमाद्यैष्टसंसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते
पाहि मां सर्वतापात्। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. ధ్యానయోగం అను 95వ దశకం సమాప్తం. 96వ దశకం భగవద్విభూతి భక్తి యోగం. త్వం హి బ్రహ్మైవ సాక్షాత్ పరమురుమహిమన్నక్షరాణామకారః तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामस्यनन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते. श्रीलक्ष्मीनारायणाभ्यां नमः. ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव. त्वं जीवस्त्वं प्रधानं यदिह भवद्रुते तन्न किञ्चित् प्रपञ्चे. श्रीलक्ष्मीनारायणाभ्यां नमः. धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तो अन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्ता स्फूर्ति प्रियत्वात्मकमखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं. श्रीलक्ष्मीनारायणाभ्यां नमः. ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत्प्रापकं तत्र तावत् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः. सक्तानां कर्मयोगस्त्वयि हि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं निरक्तास्त्वयि च धृतरसा भक्तियोगो ह्यमीषाम्. श्रीलक्ष्मीनारायणाभ्यां नमः. ज्ञानं त्वद्भक्ततां वा लघुः सुकृतवशान्मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नाकगो नारको वा. आविष्टं मां तु दैवाद्भवजलनिधिपो पोतायिते मार्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेथाः. श्रीलक्ष्मीनारायणाभ्यां नमः. अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः क्लिश्यन्तेऽतीव सिद्धिं बहुतरजनुषामन्तः ये वाप्नुवन्ति
दूरस्थः कर्मयोगोऽपि च परमफलेनन्वयं भक्तियोगः त्वामूलादेव हृद्यस्त्वरितमयि भवत्प्रापको वर्धतां मे। श्रीलक्ष्मीनारायणाभ्यां नमः। ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे त्वध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादासु शक्यं तदपि वशयितुं त्वत्कृपाचारुताभ्याम्। श्रीलक्ष्मीनारायणाभ्यां नमः। निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातश्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि विहितमना दोषबुद्ध्या भजंस्तान् पूष्णीयां भक्तिमेव त्वयि हृदयगते मंशुनं क्ष्यन्ति संगाः। श्रीलक्ष्मीनारायणाभ्यां नमः। कच्चित् क्लेशार्जितार्धक्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्माग्रहो वा चेतो मे दुःखहेतुस्तदिह गुणगणं भावयेत् सर्वकारीत्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम्। श्रीलक्ष्मीनारायणाभ्यां नमः। ऐलः प्रागुर्वशीं प्रेत्यति विवशमनाः सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णसुखतरमचरत् तद्वदुद्धूतसङ्गं भक्तोत्तंसं क्रियामां पवनपुरपते हन्त मे रुन्धिरोगान्। श्रीलक्ष्मीनारायणाभ्यां नमः। भगवद्विभूति भक्तियोगं मनु 96వ దశకం సమాప్తం। ఏకాదశ స్కంధ పరిచ్ఛేదం సమాప్తం। శ్రీమన్నారాయణీయం ద్వాదశ స్కంధ పరిచ్ఛేదం 97వ దశకం ఉత్తమ భక్తి ప్రార్థన మార్కండేయోపాఖ్యానం। त्रैगुण्याद्भिन्नरूपं भवति हि भुवने हीनमध्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः त्वत्क्षेत्रत्वन्निषेवादितु यदिह पुनस्त्वत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनतो मंक्षुसिद्धो भवेयम्।
श्रीलक्ष्मीनारायणाभ्यां नमः। त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तैः सेव्यमानानपि चरितचरापि निगमपथास्तत्फलान्यप्यवाप्ताः मत्तस्त्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्तान् विषादान्। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वल्लोकादन्यलोकः क्वनु भयरहितो यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूः पद्मनाभ। एवं भावे त्वधर्मार्जितबहुतमसां का कथा नारकाणां तन्मे त्वं छिन्धि बन्धं वरद कृपणबन्धो कृपापूरसिन्धो। श्रीलक्ष्मीनारायणाभ्यां नमः। याथार्थ्यात्वन्मयस्येव हि मम न विभो वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवती च भिदातावती तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसान् नापरो निर्व्यथात्मा। श्रीलक्ष्मीनारायणाभ्यां नमः। जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामाशुद्धबद्धेर्न च लघुमनसशोधनं भक्तितोऽन्यत् तन्मे विष्णो कृपीष्ट तन्मे विष्णो कृषीष्ठास्त्वयि कृतसकलप्रार्पणं भक्तिभारम् येन स्यामंशु किञ्चित् गुरुवचनमिलत्वत्प्रबोधस्त्वदात्मा। श्रीलक्ष्मीनारायणाभ्यां नमः। शब्दब्रह्मण्यपीह प्रयतितमनसस्त्वां न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामाः सकलमलहरा दिव्यलीलावताराः सच्चित्सान्द्रं च रूपं तव न निगदितं तां न वाचं धियासम्। श्रीलक्ष्मीनारायणाभ्यां नमः। यो यावान् यादृशोऽता त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावस्त्वदनुभजनमेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रिप्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजानतिनुतिगुणकर्मानुकीर्त्यादरोऽपि। श्रीलक्ष्मीनारायणाभ्यां नमः।
येद्यल्लभ्येत तत्तस्तव समुपहृतं देवदासोऽस्मि तेऽहं त्वद्गेहान्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसितचतुर्बाहु बाहुम् आराधये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततमभीष्यन्दतां भक्तियोगः। श्रीलक्ष्मीनारायणाभ्यां नमः। ऐक्यं ते दानहोमव्रतनियमतपःसाङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयेष्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णा वातालयेश। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. తత్వజ్ఞానోత్పత్తియను 94వ దశకం సమాప్తం. 95వ దశకం ధ్యానయోగం. ఆదౌ హిరణ్యగర్భీం తనుమవికలజీవాత్మికామాస్థితస్త్వం जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विस्मयोने तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन छित्त्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव। श्रीलक्ष्मीनारायणाभ्यां नमः। सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवार चित्तं तावद्गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिशरणमिति भवान् हंसरूपी न्यगादीत्। श्रीलक्ष्मीनारायणाभ्यां नमः। सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च सान्ता बहुविधगतयः कृष्ण तेभ्यो भवेयुः। त्वं चाचख्याथ सख्येन नुमहिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात्। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वद्भक्त्या तुष्टबुद्धे सुखमिह चरतो विच्युतास्य चास्याः सर्वाः स्युः सौख्यमय्यः सलिलकुहरगस्येव तोह्यैकमय्यः सोऽयं खल्विन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्याः
नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रियाशान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः। सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारु प्रपञ्चम्। त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मिदः क्वेन्द्रियाणाम्। श्रीलक्ष्मीनारायणाभ्यां नमः। चित्तार्द्रीभावमुच्चैर्वपुषु च पुलकं हर्षभाष्पं च हित्वा चित्तं शुध्येत् कथं वा किमु बहुतपसा विद्यया वीतभक्तेः। त्वद्गाथास्वादसिद्धां जनसततमरीमृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तयो तर्ककोट्या। श्रीलक्ष्मीनारायणाभ्यां नमः। ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्षः पूरकाद्यैर्जितपवनपथश्चित्तपद्मं त्ववाञ्छम् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलजलधरश्यामलं कोमलाङ्गम्। श्रीलक्ष्मीनारायणाभ्यां नमः। आनीलश्लेष्टकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यं दार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामम् श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भोरुहललितपदं भावयेऽहं भवन्तम्। श्रीलक्ष्मीनारायणाभ्यां नमः। सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति मुहुर्धारयन्निशचितं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम्। श्रीलक्ष्मीनारायणाभ्यां नमः। इत्थं त्वध्यानयोगे सति पुनरಣಿमाद्यैष्टसंसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं
त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्। శ్రీలక్ష్మీ నారాయణాభ్యాం నమః. ధ్యానయోగం అను 95వ దశకం సమాప్తం. 96వ దశకం భగవద్విభూతి భక్తి యోగం. త్వం హి బ్రహ్మైవ సాక్షాత్ పరమురుమహిమన్నక్షరాణామకారః तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामस्यनन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते. శ్రీలక్ష్మీ నారాయణాభ్యాం నమః. ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव. त्वं जीवस्त्वं प्रधानं यदिह भवद्रुते तन्न किञ्चित् प्रपञ्चे. శ్రీలక్ష్మీ నారాయణాభ్యాం నమః. धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तो अन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्ता स्फूर्ति प्रियत्वात्मकमखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं. శ్రీలక్ష్మీ నారాయణాభ్యాం నమః. ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत्प्रापकं तत्र तावत् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः. सक्तानां कर्मयोगस्त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं निरक्तास्त्वयि च धृतरसा भक्तियोगो ह्यमीषाम्. శ్రీలక్ష్మీ నారాయణాభ్యాం నమః. జ్ఞానం త్వద్భక్తతాం వా లఘుః సుకృతవశాన్మర్త్యలోకే లభంతే తస్మాత్ తత్రైవ జన్మ స్పృహయతి భగవన్ నాకగో నారకో వా. आविष्टं मां तु दैवाद्भवजलनिधिपो पोतायिते मार्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेथाः. శ్రీలక్ష్మీ నారాయణాభ్యాం నమః. अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः
क्लिश्यं तेऽतीव सिद्धिं बहुतरजनुषामन्त ये वाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफलेनन्वयं भक्तियोगः त्वामूलादेव हृद्यस्त्वरितमयि भवत्प्रापको वर्धतां मे। श्रीलक्ष्मीनारायणाभ्यां नमः। ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे त्वध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादासु शक्यं तदपि वशयितुं त्वत्कृपाचारुताभ्यां। श्रीलक्ष्मीनारायणाभ्यां नमः। निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातश्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि विहितमना दोषबुद्ध्या भजंस्तान् पूष्णीयां भक्तिमेव त्वयि हृदयगते मंशुनं क्ष्यन्ति संगाः। श्रीलक्ष्मीनारायणाभ्यां नमः। कच्चित् क्लेशार्जितार्थक्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्माग्रहो वा चेतो मे दुःखहेतुस्तदिह गुणगणं भावयेत् सर्वकारीत्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम्। श्रीलक्ष्मीनारायणाभ्यां नमः। ऐलः प्रागुर्वशीं प्रेत्यति विवशमनाः सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णसुखतरमचरत् तद्वदुद्धूतसङ्गं भक्तोत्तंसं क्रियामां पवनपुरपते हन्त मे रुन्धिरोगान्। श्रीलक्ष्मीनारायणाभ्यां नमः। भगवद्विभूति भक्तियोगं मनु 96వ దశకం సమాప్తం। ఏకాదశ స్కంధ పరిచ్ఛేదం సమాప్తం। శ్రీమన్నారాయణీయం ద్వాదశ స్కంధ పరిచ్ఛేదం 97వ దశకం ఉత్తమ భక్తి ప్రార్థన మార్కండేయోపాఖ్యానం। त्रैगुण्याद्भिन्नरूपं भवति हि भुवने हीनमध्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः त्वत्क्षेत्रत्वन्निषेवादितु यदिह पुनस्त्वत्परं तत्तु सर्वं
प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनतो मंक्षुसिद्धो भवेयम्। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादीष्वपि च सममतिर्मुच्यमानावमानस्पर्धासूयादि दोषः सततमखिलभूतेषु सम्पूजये त्वाम्। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिं कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयं त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणासः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम्। श्रीलक्ष्मीनारायणाभ्यां नमः। तं चैनं भक्तियोगं दृढयितुमयि मे साध्यमारोग्यमायुः दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धं मार्कण्डेयो हि पूर्वं गणकनिगदितद्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव भटनिवहैः द्रावयामास मृत्युम्। श्रीलक्ष्मीनारायणाभ्यां नमः। मार्कण्डेयः चिरायुः स खलु पुनरपि त्वत्परः पुष्पभद्रातीरे निन्ये तपस्यन्नतुलसुखरति षट्तु मन्वन्तराणि देवेन्द्रसप्तमस्तं सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैर्न तु पुनरसकत्वज्जनं निर्जयेत् कः। श्रीलक्ष्मीनारायणाभ्यां नमः। प्रीत्या नारायणाख्यस्त्वमथ नरसखः प्राप्तवानस्य पार्श्वं तुष्ट्या तोष्टूयमानः स तु विविधवरैः लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनर्वृणोद्भक्तितृप्तान्तरात्मा माया दुःखानभिघ्नस्तदपि मृगयते नूनमाश्चर्यहेतोः। श्रीलक्ष्मीनारायणाभ्यां नमः। या ते त्वय्यासु वाताकुलजलदगलतोयपूर्णातिघूर्णत् सप्तार्णो राशिमग्ने जगति स तु जले सम्भ्रमन् वर्षकोटिः दीनः प्रैक्लिष्ट दूरे
वटदलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीयम्। श्रीलक्ष्मीनारायणाभ्यां नमः। दृष्ट्वा त्वां हृष्णरोमा त्वरितमुपगतः स्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टपौघम्। भूयोऽपि श्वासवातैर्बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदादाश्लेष्टुकामस्त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासीत्। श्रीलक्ष्मीनारायणाभ्यां नमः। गौर्या सार्धं तदग्रे पुरभिदथ गतिस्त्वत्प्रिय प्रेक्षणार्थी सिद्धानेवास्य दत्त्वा स्वयमयमजरामृत्युतादीन् गतोऽभूत्। एवं त्वत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मूर्तित्रय्यात्मकस्त्वं ननु सकलनियन्तेति सुव्यक्तमासीत्। श्रीलक्ष्मीनारायणाभ्यां नमः। त्र्यंसेऽस्मिन् सत्यलोके विधिहरपुरभिन्मन्दिराण्यूर्ध्वमूर्ध्वम् तेभ्योऽप्यूर्ध्वं तु मायाविकृतिविरहितो भाति वैकुण्ठलोकः। तत्र त्वं कारणम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात्। श्रीलक्ष्मीनारायणाभ्यां नमः। उत्तम भक्ति प्रार्थना మార్కండేయోపాఖ్యానం మనం 97వ దశకం సమాప్తం. 98వ దశకం బ్రహ్మవదన జగదుత్పత్యాది వర్ణనం. యస్మిన్నేతద్విభాతం యత ఇదమభవద్యేన చేదం యయేతద్ యోస్మాదుత్తీర్ణరూపః खलु सकलमिदं भासितं यस्य भासा। यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्णा तस्मै नमस्ते। श्रीलक्ष्मीनारायणाभ्यां नमः। जन्माथो कर्मनाम स्फुटमिह गुणदोषाधिकं वा न यस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी। बिभ्रच्छक्तिररूपोऽपि च बहुतररूपो वभात्यद्भुतात्मा। तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। श्रीलक्ष्मीनारायणाभ्यां नमः।
नोतिरियं चं न मर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सदसद्वापि ते रूपमाहुः शिष्टं यत्स्यान्निषेधे सति निगमशतैर्लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। श्रीलक्ष्मी नारायणाभ्यां नमः। मायायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि भूतग्रामेन्द्रियाद्यैरपि सकलजगत्स्वप्नसङ्कल्पकल्पम् भूय संहृत्य सर्वं कमठ इव पदान्यात्मना कालसेक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते कृष्णा तस्मै नमस्ते। शब्दब्रह्मेति कर्मेत्यणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्णा तस्मै नमस्ते। श्रीलक्ष्मी नारायणाभ्यां नमः। सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा धत्तेया सावविद्या गुणफणिमतिवद्विश्वदृश्यावभासम् विद्या त्वं सैव याता श्रुतिवचनलवैर्यत्कृपास्यन्दलाभे संसारारण्यसद्यस्त्रुटनपरसुतामेति तस्मै नमस्ते कृष्णा तस्मै नमस्ते। भूषासु स्वर्णवद्वा जगति घटसरावादिके मृत्तिकावत् तत्त्वे संचिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टुः प्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्णा तस्मै नमस्ते। श्रीलक्ष्मी नारायणाभ्यां नमः। यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजाद्याः पुनरुचितबलिनाहरं तेऽनुकालम् येनैवारोपिताः
प्राङ्निजपदमपि तेज्यावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्णा कुरुमः प्रणामम् कृष्णा कुरुमः प्रणामम् श्रीलक्ष्मीनारायणाभ्यां नमः। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रिसानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपम् तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजे त्वाम्। श्रीलक्ष्मीनारायणाभ्यां नमः। सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपमपरमानन्दसान्द्रप्रकाशम्। श्रीलक्ष्मीनारायणाभ्यां नमः। दुर्वारं द्वादशारं त्रिशतपरिमिळत् षष्टिपर्वाभिवीतं सम्भ्राम्येत् क्रूरवेगं क्षणमनुजगदाच्छिद्यसन्धावमानम् चक्रं ते कालरूपं व्यथयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात् कृष्णा पाहि सर्वामयौघात्। श्रीलक्ष्मीनारायणाभ्यां नमः। జగదుత్పత్యాది వర్ణనమ్మను 98వ దశకం సమాప్తం. శ్రీమన్నారాయణీయం 99వ దశకం భగవన్మహిమ. विष्णोर्वीर्याणि को वा कथयतु धरणेः कश्च रेणून्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियायां त्वद्भक्ता यत्र माद्यन्त्यमृतरसमरं दस्य यत्र प्रवाहः। श्रीलक्ष्मीनारायणाभ्यां नमः। आद्यायाशेषकर्त्रे प्रतिनिमिषनवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्म यो वा महदिह महतो वर्णयेत् सोऽयमेव प्रीतः पूर्णो यशोभिस्त्वरितमभिसरेत्
प्राप्यमन्ते पदं ते। श्रीलक्ष्मीनारायणाभ्यां नमः। हे स्तोतारः कवीन्द्रास्तमिह खलु यथा चेतयेद्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपातलीलाकथाभिः। जानन्तश्चास्य नामान्यखिलसुखकराणीति सङ्कीर्तयध्वं। हे विष्णो कीर्तनाद्यैस्तन खलु महतस्तत्त्वबोधं भजेयम्। श्रीलक्ष्मीनारायणाभ्यां नमः। विष्णोः कर्माणि सम्पश्यत मनसि सदा यैः सधर्मान् बध्नाद्। यानीन्द्रस्यैष भृत्युः प्रियसख इव च व्यातनोत्क्षेमकारी। वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं विप्रेन्द्राजागरूकाः कृतबहुनुतयो ये च निर्भासयन्ते। श्रीलक्ष्मीनारायणाभ्यां नमः। नो जातो जायमानो अपि च समधिगतस्त्वन्महिम्नो वसानं। देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो। तं त्वां संस्तौमि नानाविधनुतिवचनैरस्य लोकत्रयस्य प्यूर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके। श्रीलक्ष्मीनारायणाभ्यां नमः। आपः सृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे दधुस्त्वां। यत्र त्वय्येव जीवा जलशयनहरे सङ्गताैक्यमापन्। तस्याजस्य प्रभो ते विनिहितमभवत् पद्ममेकं हि नाभौ। दिक्पत्रं यत्किलाहुः कनकधरणिभृत्कर्णिकं लोकरूपम्। श्रीलक्ष्मीनारायणाभ्यां नमः। हे लोका विष्णुरेतद्भुवनमजनयत्तन्न जानीथ यूयम्। युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपं। निहारप्रख्यमाया परिवृतमनसो मोहितानामरूपैः प्राणप्रीत्येकतृप्ताश्चरथमखपरा हन्तनेच्छामुकुन्दे। श्रीलक्ष्मीनारायणाभ्यां नमः। मूर्ध्नामाक्षां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वं। तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि। भूतं भव्यं च सर्वं परपुरुष भवान्। किं च देहेन्द्रियादि स्वाविष्टो ह्युद्गतत्वादमृतसुखरसं चानुभुङ्क्षे त्वमेव। श्रीलक्ष्मीनारायणाभ्यां नमः। ये तु त्रैलोक्यरूपं दधदपि च ततो
निर्गतानन्तशुद्ध ज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत् स्तोकस्ते भागयेवाखिलभुवनतया दृश्यते त्र्यंशकल्पम् भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते कृष्णा भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्वं व्यक्तं चाप्येतदेव स्फुटममृतरसाम्भोधिकल्लोलतुल्यम् सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्तीं मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां कृष्णारोगात्। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. భగవన్మహిమాను 99వ దశకం సమాప్తం. 100వ దశకం కేశాది పాదాంత రూపవర్ణనం. అగ్రే పశ్యామి తేజో నిబిడతరకలాయావలీలోభనీయం పీయూషాప్లావితోహం తదను తదుదరే दिव्यकैशोरवेशं तारुण्यारम्भरम्यं परमसुखरसास्वादरो माञ्चिताङ्गैः आवीतं नारदाद्यैर्विलसदुपनिषत् सुन्दरी मंडलैश्च. श्रीलक्ष्मीनारायणाभ्यां नमः. नीलाभं कुञ्चिताग्रं घनममलतरं संयतं चारुभङ्ग्या रत्नोत्तंसाभिरामं वलहितमुदयच्चन्द्रकैः पिञ्छजालैः मन्दारस्रज्निवीतं तव पृथुकबरीभारमालोकयेऽहं स्निग्धश्वेतोर्ध्वपुण्ड्रामपि च सुललितां फालबालेन्दुवीधीं. श्रीलक्ष्मीनारायणाभ्यां नमः. हृद्यं पूर्णानुकम्पार्णवमृदुलहरी चञ्चलभ्रूविलासैः आनीलस्निग्धपक्ष्मावळिपरिलसितं नेत्रयुग्मं विभोते सान्द्रच्छायं विशालारुणकमलदलाकारमामुग्धतारं कारुण्यालोकलीलाशिशिरितभुवनं क्षिप्यतां मय्यनाथे. श्रीलक्ष्मीनारायणाभ्यां नमः. उत्तुङ्गोल्लासिनासं हरिमणिमुकुरप्रोल्लसद्गण्डपाळी व्यालोलत्कर्णपाशां चितमकरमणिकुण्डलद्वन्द्वदीप्रम् उन्मीलद्धं तपङ्क्तिस्फुरदरुणतरच्छायबिम्बाधरान्तः प्रीतिप्रस्यन्ति मन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे. श्रीलक्ष्मीनारायणाभ्यां नमः.
बाहुद्वं द्वेन रत्नोज्ज्वलवलयभृता सोढपाणि प्रवाळे नोपातां वेणुनाळीं प्रसृतनखमयूखाङ्गुलीसङ्गसराम् कृत्वा वक्त्रारविन्दे सुमधुरविकसद्रागमुद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वं शिशिरितभुवनैः सिञ्च मे कर्णवीधिम्। श्रीलक्ष्मीनारायणाभ्यां नमः। उत्सर्पत्कौस्तुभश्रीततिभिररुणितं कोमलं कण्ठदेशं वक्षः श्रीवत्सरम्यं तरलतरसमुद्दीप्रहारप्रतानं नानावर्णप्रसूनावळिकिसलयिनीं वन्यमालां विलोलल्लोलं बां लम्बमानामुरसितव तथा भावये रत्नमालाम्। श्रीलक्ष्मीनारायणाभ्यां नमः। अङ्गे पञ्चाङ्गरागैरतिशयविकसत्सौरभा कृष्णलोकम् लीनानेकत्रिलोकी विततमपि कृशां बिभ्रतं मध्यवल्लीं शेक्रास्मन्यस्ततप्तोज्ज्वलकनकनिभं पीतचेलं दधानं ध्यायामो दीप्तरश्मि स्फुटमणिरसना किङ्किणीमण्डितं त्वाम्। श्रीलक्ष्मीनारायणाभ्यां नमः। ऊरुचारुतवोरुघनमसृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभं विशङ्क्य ध्रुवमनिशमुभौ पीतचेलावृताङ्गौ आनम्राणां पुरस्तान्यसनधृत समस्तार्धपाळी समुद्गत छायं जानुद्वयं चक्रमपृथुलमनोज्ञे च जङ्घे निषेवे। श्रीलक्ष्मीनारायणाभ्यां नमः। मञ्जीरं मुञ्जनादैरिव पदभजनं श्रेय इत्यालपन्तं पादाग्रं भ्रान्तिमज्जत्प्रणतजनमनो मन्दरोद्धारकूर्मम् उत्तुङ्गाताम्रराजन्नखरहिमकरज्योत्स्नया चाश्रितानां सन्तापध्वान्तहं त्रीं ततिमनुकलये मङ्गलामङ्गुलीनाम्। श्रीलक्ष्मीनारायणाभ्यां नमः। योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्षद्युतरुकिसलयं नाथ ते पादमूलम्। नित्यं चित्तस्थितं मे पवनपुरपते कृष्णा कारुण्यसिन्धो हत्वा निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मीम्। श्रीलक्ष्मीनारायणाभ्यां नमः। अज्ञात्वा ते महत्त्वं
यदिह निगदितं विश्वनाथ क्षमेथाः स्तोत्रं चैतत्सहस्रोत्तरमधिकतरं त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्वीतं लीलावतारैरिदमिह कुरुताम् आयुरारोग्यसौख्यम्। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. భగవంతుని దివ్యమంగళ స్వరూప వర్ణనం అను 100వ దశకం సమాప్తం. ద్వాదశ స్కంధ పరిచ్ఛేదం సమాప్తం. శ్రీమన్నారాయణీయం సమాప్తం. ఇది శ్రీమన్నారాయణీయం సప్తాహ పారాయణ విధానేన సప్తమ దివస పారాయణం సంపూర్ణం. నారాయణీయం గ్రంథం సర్వము సంపూర్ణం. ఏతత్ఫలం సర్వం సద్గురుచరణారవిందార్పణమస్తు. యదక్షరపదభ్రష్టం మాత్రాహీనం చ యస్మరేత్ తత్సర్వం క్షమ్యతాం దేవా నారాయణ నమోస్తుతే. నారాయణ నమోస్తుతే. నారాయణ నమోస్తుతే. మంగళాశాసనం చెప్పుకుందామమ్మా. ఓం సహనా భవతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం శాంతి శాంతి శాంతి. కరచరణకృతం వా కాయజం కర్మజం వా శ్రవణనయనజం వా మానసం వాపరాధం విహితమపి హితం వా సర్వమేతత్ క్షమస్వ. జై జై కరుణాబ్ధే శ్రీ ప్రభో సాయినాథ. ఏతత్ఫలం సర్వం సద్గురుచరణారవిందార్పణమస్తు. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద. నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద. నారాయణ నారాయణ గోపాల శ్రీమన్నారాయణ నారాయణ గోపాల. నారాయణ నారాయణ గోపాల లక్ష్మీనారాయణ నారాయణ గోపాల. సద్గురు సమేత శ్రీలక్ష్మీనారాయణ గురువాయూరు పురాధీశ ఉమామహేశ్వర శ్రీ సీతారామలక్ష్మణ భరత శత్రుఘ్న సహిత హనుమచ్చరణారవిందార్పణమస్తు. సద్గురవే నమః. శ్రీమాత్రే నమః. శుభం భూయాత్. సర్వే జనాః సుఖినో భవంతు. సమస్త సన్మంగళాని సంతు. లోకాః సమస్తాః సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి. స్వస్తి.